ओं श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भुवादिप्रकरणं पठन्तः स्मः। भुवादिप्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चचत्वारिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चचत्वारिंशे पाठे सर्वादौ तावत् वयं सूत्रं पठितवन्तः आडजादीनाम्। अस्य सूत्रस्य अर्थः दृष्टः। अजादीनाम् आट् स्यात् लुङादिषु इति। ततः अटोपवादः अयम् इति तत्र मूले एव उक्तं तत्पठितं। किञ्च आटश्च इत्यनेन वृद्धिः भवति। आ एध् अत इत्यवस्थायाम् ऐधत् इति रूपं सिद्ध्यति। ऐधता इति रूपं सिद्ध्यति। ततश्च ऐधत ऐधेताम् ऐधन्त ऐधथाः ऐधेथाम् ऐधध्वम् ऐधे ऐधावहि ऐधामहि इत्यादीनि रूपाणि अस्माभिः तत्र साधितानि। तदनन्तरं तत्र अग्रिमं सूत्रम् अस्माभिः पठितं लिङः सीयुट् इति। तत्र लिङात्मनेपदस्य सीयुडागमः स्यात् इति अर्थः अस्माभिः दृष्टः। ततः उक्तं सलोपः इति। नाम लिङः सलोपो नन्त्यस्य इत्यनेन सकारस्य लोपोऽपि भवति। एधेत इत्यत्र तु सीयुटः इ इत्येव अवशिष्यते। यकारोऽपि लुप्यते, सकारोऽपि लुप्यते। स च विशेषः प्रक्रियायाम् अस्माभिः दृष्टः एव। ततः एधेयाताम् इति रूपं द्विवचने साधितं। बहुवचने तत्र विशेषः दृष्टः झस्य रन् इति। सूत्रार्थः लिङो झस्य रन् स्यात् इति एवम् अस्माभिः पठितः। एधे रन् इति रूपं साधितं। ततः मध्यमपुरुषस्य एधेधाः एधेयाधाम् एधेध्वम् इति इमानि अपि रूपाणि तत्र दृष्टानि। उत्तमपुरुषे तु कश्चन विशेषः पठितः। तदर्थम् अग्रे सूत्रमेव तत्र अस्माभिः आरब्धम्। इटोत् इति। तस्य अर्थः पठितः। लिङादेशस्य इटः अत् स्यात् इति। ततः एधेया इति रूपम् उत्तमपुरुषस्य एकवचने साधितं। द्विवचने एधेवहि, बहुवचने एधेमहि इमानि रूपाणि साधितानि। ततः आशीर्लिङि कः विशेषः भवति इत्येतस्मिन् विषये तत्र किञ्चित् पठितं। कानिचन रूपाणि नाम तत्र
प्रथमपुरुषस्य एकवचनस्य रूपमपि अस्माभिः तत्र साधितं। तत्र उक्तम् आशीर्लिङ्गे आर्धधातुकत्वात् लिङ्गः सलोपो न, नाम तत्र लिङ्गस्सलोपोऽनन्त्यस्य इत्यस्य कृते तस्य लिङ्गः आर्धधातुकत्वम् अपेक्षितं भवति। आशीर्लिङ्गे तु लिङ्गाशिषि इत्यनेन नैव, तस्य सार्वधातुकत्वम् अपेक्षितं भवति। कस्य कृते? लिङ्गस्सलोपोऽनन्त्यस्य इत्यस्य कृते। परन्तु आशीर्लिङ्गे तु लिङ्गाशिषि इत्यनेन आशिषि लिङ्गः आर्धधातुकत्वम् उच्यते। आर्धधातुकत्वम् अस्ति इति कारणात् तत्र इडागमः क्षन्तव्यः, तत्र सलोपः न भवति इति भावः। केन? लिङ्गस्सलोपो नन्त्यस्य इत्यनेन। ततः मूले एव उक्तं सीयुट् सुटोः प्रत्ययावयवत्वात् षत्वम्, एवं खलु? नाम एधिशीष्ट इत्यत्र सीयुडपि भवति, सुट् अपि भवति। उभयोः सकारस्य स्पष्टतया श्रवणं भवति। अतः एधिशीष्ट इति रूपं तत्र सिद्धं भवति। एतावन्ति रूपाणि आशीर्लिङ्लकारे अस्माभिः गते पाठे साधितानि। इदानीं तत्र वस्तुतः एकमेव रूपं गते पाठे साधितं वर्तते। आशीर्लिङ्लकारस्य एकमेव रूपं गतपाठे साधितं वर्तते। अन्यानि रूपाणि तु द्रष्टव्यानि वर्तन्ते। ततश्च गतपाठस्य अन्ते व्याख्यायाः याः पङ्क्तयः अस्माभिः पठिताः ताः एवं। तत्र उक्तं लक्ष्यभेदात् पुनः प्रवृत्तिरिति भावः, युगपद् एव उभयोः षत्वम् इत्यन्ये, एधिशीष्टेति आशिषि लिङ्गः तादेशः, आर्धधातुकत्वात् नशपु सीयुट्, तकारस्य सुट्, सीयुटः सकारात् प्रागिडागमः, यलोपः, सीयुटः सुटश्च सकारस्य षत्वं, तकारस्य ष्टुत्वेन टकारः इत्येवं रीत्या गतपाठस्य अन्ते बालमनोरमा व्याख्या स्पृष्टा। अधुना अग्रिमस्य पाठस्य आरम्भो भवति। भुवादिप्रकरणस्यास्य अस्माकं क्रमे अयं 46 पाठः आरब्धः भवति। तत्र 46 पाठस्य आरम्भे आशीर्लिङ्लकारस्य अग्रे क्रियापदानि अवलोकनीयानि वर्तन्ते। व्याख्याता इङ्गितं करोति एधिषीयास्तामिति। मूले एधिषीयास्तामिति क्रियापदं प्रदत्तं वर्तते। इदम् आशीर्लिङ्लकारे तत्र मध्यमपुरुषस्य प्रथमपुरुषस्य द्विवचनं भवति। तत्र कथयति व्याख्याता अग्रे आतां सीयुट् नाम एध् आताम्, एध् नाम आतामः सीयुडागमः केन? तत्र लिङ्गस्सीयुट् इत्यनेन। सम्यक्। तर्हि एध् सीय आतां कथयति आकारात् उपरि तकारात् प्राक् सुट्। अत्र अवधानं कर्तव्यम्। आतामि यः तकारः वर्तते तस्मात् पूर्वं सुडागमः। नाम आकारात् उपरि अर्थात् आकारात् परतः, आकारात् परे
तकाराच्च प्राक् नाम सुट् तिथोः इत्युच्यते खलु। तदर्थं तकारः परतः अपेक्षितः अथवा थकारः परतः अपेक्षितः। अतः प्रकृते अपि तकारात् प्राक् सुट् भवति। सम्यक् का स्थितिः जायते? एध् सीय आस्ताम्। नाम आताम् इत्यत्र तकारात् पूर्वम् आकारानन्तरं सुट्। एध् सीय आस्ताम् कथयति? सीयुटः प्रागिट् एवं खलु। आर्धधातुकस्य इडबलादेः इत्यनेन इडागमः। सम्यक्। अतः एध् इ सीय आस्ताम्। सम्यक् कथयति? तदुत्तरस्य सकारस्य षत्वम् एवं खलु। एधि ततः उत्तरस्य सकारस्य षत्वम् एवं खलु। तर्हि एध् इ शीय एधिशीयास्ताम् एवं खलु। मेलनेन एधिशीयास्ताम् इति रूपं सिद्धं भवति। तर्हि मध्यमपुरुषस्य क्षन्तव्यः प्रथमपुरुषस्य द्विवचनस्यापि द्विवचने इदं रूपमपि सिद्धं। बहुवचने व्याख्याता अग्रे कथयति एधिशीरन् इति मूले पश्यन्तु। एधिशीरन् एवं रीत्या क्रियापदम् अस्ति। तत्र कथयति झस्यरन्। झ स्थाने रन् इति भवति। नाम एध् रन्। आदौ तु एध् झ एध् रन्। रनः नकारलोपस्तु न भवति इति पूर्वम् अस्माभिः विस्तरेण सिद्धान्तः पठितः। नाम इतसंज्ञत्वात् लोपः न भवति। नाम इतसंज्ञा एव न भवति इति भावः। ततः अग्रे कथयति सीयुट्। रनः सीयुडागमः। एध सीय रन् इडागमः कस्य? सीयुटः। एध इ सीय रन् यकारलोपः। एधि सीय रन् यकारलोपः कृतः खलु। तर्हि यकारः न श्रूयते खलु। एधिसि रन् षत्वं नाम सकारस्य स्थाने षकारः। एधिषि रन् एधिषीरन् इति च रूपं सिद्धं भवति। इत्येवं प्रकारेण प्रकृते प्रथमाविभक्तेः क्षन्तव्यः प्रथमपुरुषस्य सर्वाणि रूपाणि सिद्धानि भवन्ति। अग्रे क्रियापदम् अस्ति मध्यमपुरुषस्य एकवचने एधिशीष्ठा इति व्याख्याता इङ्गितं करोति। मूले प्रदत्तमस्ति एधिशीष्ठाः इति। कथयति थास् नाम थकारस्य थास् नाम वस्तुतः थकारस्य थास् इति वक्तुं युज्यते वा? युज्यते खलु। युज्यते न युज्यते। थकारस्य थासादेशः भवति इति नास्ति खलु। त आतान् झ थास् आथान् ध्वम् एवं खलु। थास् यः वर्तते सः थकारस्य न भवति खलु। सः तु लिङः स्थाने भवति वा न वा? अतः कुतः इदं थकारस्य इत्युच्यते? थकारस्य सुट् इति तु युज्यते। अतः प्रकृते लिङः इति वक्तव्यम् एवं खलु। अथवा मया एव अभिप्रायः न गृह्यमाणः वर्तते। एवं किल। अतः नैव अहमेव असङ्गतं पठन् अस्मि क्षन्तव्यः। यतोहि थकारस्य ष्टुत्वेन ठकारः इत्यस्ति अग्रे।
थास् अस्ति साक्षात् अग्रे मया पङ्क्तौ एव तत्र सम्यक् सम्बन्धः न स्थापितः। थकारस्य इति पठित्वा तस्याः एव पङ्क्तेः आरम्भात् पुनः योजयितुं गतः, क्षन्तव्यः मम एषः प्रमादः। पुनः वदामि, एधिशिष्ठा इति अनन्तरं वर्तते थास्, केवलः थास्। का स्थितिः? एध् थास्, अनन्तरं सियुट्, नाम थासः सियुडागमः। एध् सिय थास्, कथयति थकारस्य सुट्, नाम थास् इत्यत्र यः थकारः वर्तते तस्य सुट् तिथोः इत्यनेन सुडागमः, टित्वात् आद्यवयवः, सुटः स् अवशिष्यते। एध् इ नैव, एध् सीय स थास्, सम्यक्। स्यूटः प्राग् इट्, एध् इ सीय स थास्, सकारद्वयस्य षत्वं, नाम एध् इ सीय, नाम सकारस्य सीय इत्यस्य यः सकारः तस्य षत्वम्। एधिशीय स् थास्, एवं खलु। तत्र थासः यः सुडागमः कृतः तस्यापि षत्वम्, एवं खलु। अथ एधि शी य, एवं खलु, थास्। एधि शी कथम्? एधि शीय स् थास्। सियुटः यकारः कुत्र गतः? एधिशीष्ठाः इत्युच्यते खलु। अतः सियुटः यः यकारः वर्तते तस्य लोपो विवर्वलित्यनेन लोपः अपि कथनीयः खलु, वा न वा? अन्यथा इष्टानां रूपाणाम् अत्र सिद्धिर्न जायेत किल इति चिन्तयामि। एधिशीया एधिशीष्ठाः इति खलु वर्तते। एधिशीष्ठाः इति खलु साधनीयं वर्तते। अतः प्रकृते एधिशीष्ठाः इत्यत्र यः यकारः सीय इत्यस्य यः यकारः वर्तते तस्य लोपो विवर्वलित्यनेन लोपः वक्तव्यः। एवं खलु। यथा तत्र एधिशीरन् इत्यत्र लोपः उक्तः, अतः थास् सियुट् सकार थकारस्य सुट्, सियुटः प्राग् इट्, तदनन्तरं तत्र वक्तव्यं किं? यकारलोपः। एवं खलु। यकारलोपानन्तरं सकारद्वयस्यापि षत्वम्। यतोहि अन्यथा यकारः यदि अस्ति सः इणप्रत्याहारे अन्तर्भवेत्। यदि परतः परणकारेण इण गृहीतः स्यात्, सः लुप्तः चेदपि, नाम यकारलोपः लोपविवर्वलित्यनेन जातः चेदपि तत्र ईकारात् परतः अयं सुटः सकारः लभ्यते। ईकारः तु सि इत्यत्र भवत्येव। सम्यक्। अतः का स्थितिः आयाति? एधि शी ष थास्। अस्याम् अवस्थायां कथयति थकारस्य ष्टुत्वेन ठकारः। एवं खलु। स्तोः ष्टुना ष्टुः इत्यनेन थकारस्य ठकारः। अतः एधि शी ष ठास्, सकारस्य रुत्वं विसर्गश्च, तदेव कथयन्नस्ति रुत्वविसर्गौ। एधिशीष्ठाः इति रूपं तत्र सिद्धं भवति इति भावः। सम्यक्। ततः द्विवचने एधिशीष्ठा इति मध्यमपुरुषस्य एकवचने रूपं साधितं। द्विवचने एधिशीयास्थाम् इति रूपम् अस्ति।
यथा एधिषीयास्ताम् इति रूपं प्रथमपुरुषस्य द्विवचने साधितं, तद्वदेव अत्र मध्यमपुरुषस्य द्विवचने एधीषीयास्थाम् इति रूपं सिद्ध्यति। प्रत्ययगतथकारभेदः तावदेव। सम्यक्। तर्हि तत्र उच्यते आथाम् अर्थात् एध आथां सीयुट्, एधसीय आथाम्, आकारादुपरि थकारात् प्राक् सुट्, एवं किल। आकारात् परतः यः थकारः वर्तते तस्मात् प्राक् सुट् भवति। का स्थितिः जायते? एध सीय आस्थां, सीयुटः प्राग् इट्, एधि सीय आस्थां, ततः उत्तरस्य सकारस्य षत्वं, एवं खलु। ततः उत्तरस्य सकारस्य षत्वं नाम एधिषीयास्थां, नाम शीय इत्यत्र यः सकारः वर्तते, नाम ततः उत्तरस्य नाम इटः उत्तरस्य इति भावः। नाम इडागमः यदा कृतः तदा निमित्तं लब्धम्, इण लब्धः, अतः इणः परत्वात् विद्यमानस्य सकारस्य तत्र षत्वं भवति। अतः तत्र एधिषीयास्थाम् इति रूपमपि सिद्धं भवति। सम्यक्। इदानीं मध्यमपुरुषस्य बहुवचने तत्र रूपं भवति किम्? एधिषीध्वम् इत्येवं। सम्यक्। तत्र कथयति व्याख्याता ध्वम्, एवं किल। नाम एधध्वं, ततः सीयुट्, नाम तस्य सीयुडागमः भवति। एध सीयध्वम्, एवं किल। यलोपः नाम यकारस्य लोपो भवति। अत्र सम्यक् स्मारयन् अस्ति, यलोपः उपरि अपि स्मर्तव्यः। एधसी ध्वम्, ततः सीयुटः प्राग् इट्, इडागमः भवति। एध इ सी ध्वम् षत्वम्, एधि षी ध्वम् इत्येवम् एधिषीध्वम् इति रूपं मध्यमपुरुषस्य बहुवचने सिद्धं भवति। सम्यक्। इति अयं विशेषः। आम्, अग्रे यत्र उच्यते नाम एधिषीध्वम् इति रूपं तु सिद्धम्। अग्रे कथयति इणः परत्वेपि इण्णन्तात् अङ्गात् परत्वं नास्ति इति। इटः प्रत्ययभक्तत्वात्। कस्य विषये इदमुच्यते? इणः परत्वेपि इण्णन्तात् अङ्गात् परत्वं नास्ति। कस्य परत्वं नास्ति इति चेत् वस्तुतः अत्र आशङ्क्यते। नाम प्रकृते एधिषीध्वम् इति अस्ति खलु, एधिषीध्वं, तर्हि अत्र शी इत्यस्मात् परतः ध्वम् अथवा शीध्वम् इत्यस्य यत् परिगणनं कृतं क्व, इणः शीध्वं लुङ् लिटां ध्वोङ्गात्, एवं खलु। इणः शीध्वं लुङ् लिटां, शीध्वं लुङ् लिटाम्, एवं खलु। शीध्वम् अत्र अस्ति एव, लुङ् लिटः विषयः नास्ति, शीध्वम् इति अस्ति एव। परन्तु तत्र उच्यते नाम इणः परत्वेपि इण्णन्तात् अङ्गत्वात् परत्वं नास्ति, एवं खलु। येन प्रकृते शीध्वम् इत्यस्य ढत्वं स्यात्। नाम एधिषीध्वम् इति न भवति, एधिषीध्वम् इत्येव भवति। कुतः? यतोहि शीध्वम् इति यद्वर्तते, यच्च उक्तं क्व, तत्र इणशीध्वं लुङ्लिटां ध्वोङ्गात्, नाम इण्णन्तात् अङ्गात् परतः शीध्वं स्यात्, अथवा लुङ् अथवा लिट् इत्यस्य ध्वम् अथवा धकारः स्यात् इति खलु उच्यते। तर्हि प्रकृते शीध्वम् इति अस्ति, परन्तु सः इणः परतः अपि अस्ति यद्यपि, एवं खलु। यतोहि इडागमः कृतः वर्तते, तस्मात् परतः शीध्वम् इति अस्ति, तत्र धकारोऽपि वर्तते। तथापि
इण्णन्तात् अङ्गात् परत्वं नास्ति। एवं खलु। यतोहि इट् विहितः अस्य कस्य सीयुटः सः इण् भवति, परन्तु इण्णन्ते अङ्गे तस्य अन्तर्भावः न भवति। कुतः? इटः प्रत्ययभक्तत्वात्। नाम तत्र इट् यः उक्तः वर्तते सः कस्य उक्तः वर्तते? सीयुटः उक्तः वर्तते। सीयुट् च कस्य उक्तः वर्तते? लिङः इत्येतस्य उक्तः वर्तते। एवं खलु। सीयुट् लिङः उक्तः वर्तते इति कृत्वा तत्र तस्य एव तत्र इडागमः अपि विहितः वर्तते। सीयुट् प्रत्ययस्य अवयवः वर्तते, अतः सीयुट् सहितः प्रत्ययः भवति। सीयुट् सहितः यः प्रत्ययः अत्र परिगण्यते तस्य च अवयवः भवति इट्, यः च आर्धधातुकसेड्बलादेः इत्यनेन विहितः वर्तते। एवं किल। आर्धधातुकसेड्बलादेः इत्यनेन विहितः वर्तते इति कृत्वैव अत्र इण्णन्तम् अङ्गं वक्तुं सः इट् कारणं भवितुं नार्हति। यतोहि सः अङ्गावयवः नास्ति, अङ्गावयवभूतः नास्ति, परन्तु प्रत्ययावयवभूतः सः वर्तते। यतोहि प्रत्ययस्य सीयुट् सहितः प्रत्ययत्वं भजते। सीयुटः च इडागमः वर्तते। तर्हि आहत्य प्रकृते तत्र ध्वम् इत्यस्य एव तत्र अवयवत्वेन तिष्ठति एषः इट्, यश्च निमित्तभूतः भवितुं नार्हति। एवं खलु। अतः प्रकृते इण्णन्तात् अङ्गात् परतः शीध्वम् इति न लभ्यते इति कृत्वा तस्य धकारस्य मूर्धन्यत्वमपि न भवति, नाम मूर्धन्यादेशः न भवति। अन्यथा एधिशीढ्वम् इत्यादिकम् अनिष्टम् अत्र प्रसिद्धम् अभविष्यत् इति भावः। सम्यक् इति अस्ति। अतः एव तत्र साक्षात् उक्तवानपि एधिशीध्वम् कथयति। ततश्च इणः शीध्वम् इति ढत्वं न भवति। तेन शीध्वम् इत्यस्य धकारस्य ढत्वं न भवति इति। तदेव अस्य विचारस्य अत्र सम्यक्तया अवगमनाय इणशीध्वं गुङ्गटान्धोङ्गात् इत्यस्य सूत्रस्य अर्थः यः पठितः अस्माभिः पूर्वं सः सम्यक्तया बुद्धौ स्थापनीयः भवेदेव। एवं किल। अग्रे उच्यते एधिषीयेति इति। नाम उत्तमपुरुषस्य एकवचनं प्रति इङ्गितं कुर्वन् अस्ति व्याख्याता। कथयति तत्र इटः अत् नाम मूलेपि इदम् उक्तमेव वर्तते। एधिषीय इटः अत् नाम इट् इति प्रत्ययो भवति। एध् इट् तस्य स्थाने अत् केन इटोत् एध् अत् सीयुट्। एवं खलु। तस्य सीयुडागमः भवति। एधसीय अत् सम्यक् इट् सीयुटः इडागमः। एध इ सीय अत् षत्वम् एधि शीय अ मेलनेन एधिषीय इति रूपं तत्र सिद्धं भवति इति भावः। सम्यक्। ततः उत्तमपुरुषस्य द्विवचने यद्रूपं वर्तते तदपि साध्यते। व्याख्यातः उच्यते एधिषी वहि एधिषी मही इत्यस्ति। तत्र कथम् उच्यते आदौ विग्रहत्वेन वहिमह्योः स्यूटः इडागम इट् षत्वम्। एवं खलु। नाम महि प्रत्ययः यदा परतः भवति, क्षन्तव्यः वहि प्रत्ययः अथवा महि प्रत्ययः परतः भवति तदा सीयुड् इति आगमः भवति।
इट् च यः भवति तस्य षत्वं भवति। एवं खलु? तर्हि एध वहि, एध महि, एध सीय वहि, एध महि, एध सीय महि, एवं खलु? सीय इति प्रथमतया भविष्यति, एवं खलु? इति षत्वं, क्षन्तव्य, इट् षत्वं नाम एध इ सीय वहि षत्वम्, एध इ षी वहि, एधिषि वहि, एधिषि महि इति रूपद्वयं तत्र आशीर्लिङ्गकारे सम्पन्नं भवति। अग्रे उक्तं व्याख्यातरा इत्याशीर्लिङ्गप्रक्रिया, नाम आशीर्लिङ्गकारे एषा प्रक्रिया एवम् अवगन्तव्या इति भावः। सम्यक्। अधुना तत्र अग्रिमः कः लकारः तद्विषये तत्सम्बन्धीनि पदानि आनीय उपस्थापयति, तानि च एवम्। अधुना आशीर्लिङ्गप्रक्रियायाः कथनानन्तरम् अग्रिमः लकारः यः वर्तते लुङ्लकारः, तस्य रूपाणि, तस्य प्रक्रिया वा उच्यते अग्रे। तत्र अग्रे क्रियापदं प्रदत्तं वर्तते ऐधिष्ठा इति। व्याख्याता तत्रैव इङ्गितं कुर्वन्नस्ति, नाम मूले ऐधिष्ठा इति उक्तं वर्तते इति भावः। कथयति लुङ्, सम्यक् खलु? लुङ्लकारविधायकं सूत्रं, लुङ्लकारस्य च प्रक्रियायाः कश्चन भागः अस्माभिः पूर्वं पठितः एव अस्ति। लुङ्लकारो भवति एध लुङ्, तादेशः नाम लुङ् इति प्रत्ययस्य स्थाने त इति आदेशो भवति। एध त, च्लिः अर्थात् विकरणप्रत्ययः च्लिः इति भवति। एध च्लि त, च्लिलुङि इत्यनेन अयं भवति। सम्यक्। ततः सिच् अर्थात् च्लेः सिच् इत्यनेन च्लेः स्थाने सिच् भवति। एध इ स् त, सम्यक्। इडागमः नाम सिचः इडागमः, सिचः स् अवशिष्यते, एवं खलु? तस्य इडागमः। तर्हि एध इ स् त, एवं किल? आर्धधातुकस्य डबलादेः इत्यनेन सिचः इडागमः अत्र भवति। सम्यक्। धातोराट् नाम आडजादीनाम् इत्यनेन आडागमः भवति, यतोहि लुङ् परतः वर्तते अतः। आ एध इस् त वृद्धिः नाम आडश्च इत्यनेन वृद्धिः भवति। आ ए अनयोः स्थाने ऐ इति वृद्धिः, अतः ऐध इ स् त, ऐधि स् त। अग्रे कथयति षत्वं, सकारस्य षकारः, ऐधि ष् त, ष्टुत्वं, ष्टुनाष्टुः इत्यनेन तकारस्य टकारः। ऐधिष्ठा इति रूपं तत्र सिद्धं भवति। सम्यक्। इति तत्र लुङ्लकारस्य प्रथमपुरुषस्य एकवचने इदं रूपं सिद्धं भवति। द्विवचने व्याख्याता कथयति ऐधिषातां नाम द्विवचने एवं रीत्या रूपं भवति। आताम् अर्थात् एध आतां, च्लिः च्लिलुङि, एध च्लि आतां, सिच् च्लेः सिच्, एध सिच् आतां, सिचः स् इति अवशिष्यते। एध स् आताम्, इट् नाम सिचः इडागमः। एध इ स् आताम्, आट्
आडागमः आडजादीनाम् इत्यनेन आ एध इस आताम् षत्वं सकारस्य षकारः भवति आटश्च इत्यनेन वृद्धिः च ऐधि ष आताम् ऐधिषाताम् इति द्विवचने रूपं सिद्धं भवति। बहुवचने कश्चन विशेषः वर्तते। व्याख्याता कथयति अथ झस्य आदिर्झकारस्य आदर्झकारस्य इति जातं वर्तते। वस्तुतः आदेः इति भवेत् अत्र। यदि भवतां टीकायामपि भवतां पुस्तके अपि अयं दोषः अस्ति तर्हि परिष्करणीयः। झस्य आदेः इति तत्र कर्तव्यम्। क्षन्तव्यः। झस्य अथ झस्य आदेर्झकारस्य झोन्तः इति अन्तादेशे प्राप्ते। बहुवचने एध् झ अस्याम् अवस्थायां झकारस्य अन्तादेशः प्राप्तः। परन्तु सः तु अत्र नापेक्षितः। अतः सूत्रमत्र आरभ्यते। सूत्रं च वर्तते एवं। कथम् आत्मनेपदेष्वनतः इत्यस्ति। तत्र सूत्रस्य अर्थः द्रष्टव्यः। किम् उच्यते सूत्रेण इति। तत्र आदौ पदच्छेदः आत्मनेपदेषु इति सप्तम्यन्तं पदं भवति। अनतः इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं। प्रकृते झोन्तः इत्यस्मात् सूत्रात् झः इत्यनुवर्तते। अदभ्यस्तात् इति सूत्रात् च अत् इति अनुवर्तते। तदेव व्याख्याता कथयन्नस्ति झोन्तः इत्यतः झः इति षष्ठ्यन्तम् अनुवर्तते। कथयति आत्मनेपदेषु इति षष्ठ्यर्थे सप्तमी। आत्मनेपदेषु इत्यत्र सप्तमी अस्ति, परन्तु सा सप्तमी षष्ठ्यर्थे वर्तते व्यत्ययेन इति विशेषः। अग्रे उच्यते आत्मनेपदावयवस्य झकारस्य इति लभ्यते इति। आत्मनेपदस्य अवयवः नाम आत्मनेपदः यः वर्तते झकारः तस्य अवयवस्य इति भावः। कथयति अदभ्यस्तात् इत्यतः अदित्यनुवर्तते। सम्यक्। अनतः इत्यस्य विग्रहं कथयति न अत् अनत् तस्मात् अनतः नाम इति विग्रहः वर्तते। न अत् अनत् नै तत्पुरुषसमासः भवति। अनत् इति शब्दात् प्रकृते पञ्चमी विभक्तिः भवति इति भावः। कथयति तदाह नाम सूत्रार्थं कथयति कथम् अनकारादित्यादिना मूले अवलोकनीयम्। किमुक्तम् अनकारात् परस्य आत्मनेपदेषु झस्य अत् इत्यादेशः स्यात् इति। नाम अनकारात् परस्य नाम अकार भिन्नवर्णात् परतः भवेत् अयं कः झ। एवं खलु ह्रस्वात् अकारात् परतः अयं झ न स्यात् तावदेव। तदा अस्य झ इति वर्णस्य स्थाने अत् इति आदेशो भवति इति भावः। एवं खलु कथयति रूपम् ऐधिषत इति साधनीयं वर्तते बहुवचने। कथयति झावयवझकारस्य अत् इति आदेशः नाम एध झ। झ इति झकाराकार। झ इति झकाराकार इति झ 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 इति झ
झकाराकारयोः सङ्घातरूपः अस्ति खलु प्रत्ययः, तत्र यः झकारः वर्तते तस्य झकारस्य स्थाने अत् इति आदेशः। एवं खलु का स्थितिः जाता? एध अत् आ अर्थात् एध अता च्लि इति विकरणप्रत्ययः, एध च्लि अता च्लिलुङि इत्यनेन, तस्य स्थाने सिजादेशः एध स अता इडागमः आर्धधातुकसेडबलादेः इत्यनेन, एध इ स अत एधिस् अत आट् आडजादीनाम् इत्यनेन, आ एधि स अत वृद्धिः आडश्चित्यनेन वृद्धिः भवति। ऐध इ स अत ऐधि सत षत्वं सकारस्य षकारादेशो भवति, ऐधीषत इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः ऐधीषत इति तत्र प्रथमपुरुषस्य बहुवचने क्रियापदम् इदं सिद्धम्। मध्यमपुरुषस्य एकवचने रूपं भवति ऐधिष्ठाः। व्याख्याता तत्र कथयन् अस्ति ऐधिष्ठाः इति, मूलेपि प्रदत्तं किल रूपम् ऐधिष्ठाः। तर्हि कथं सिद्धिः इति चेत् थास् नाम एध थास् च्लि, एध च्लि थास् सिच्, एध स थास् इडागमः, एध ई थास् आडागमः, आ एध ई थास् वृद्धिः, ऐध ई थास् षत्वम्, ऐध ई सिच्, सिच् अपि अस्ति खलु, ऐध ई सिचः सकारस्य षत्वम् इति इत्यर्थः। ऐध ई ष थास् थकारस्य ष्टुत्वेन ठकारः, ऐध ई ष ठास् ऐधिष्ठास् सकारस्य ससजुषोरुः इत्यनेन रुत्वं तस्य विसर्गः ऐधिष्ठाः इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रे ऐधिष्ठाः इति मध्यमपुरुषस्य एकवचनस्य रूपम्। मध्यमपुरुषस्य द्विवचनस्य रूपं भवति ऐधिषियास्थाम्, क्षन्तव्य ऐधिषाथाम् इति, ऐधिषाथाम् इति कथयति। आथाम् अर्थात् एध आथाम् च्लि, च्लिलुङि इत्यनेन च्लि विकरणप्रत्ययः, एध च्लि आथाम् सिच्, च्लेः सिच् इत्यनेन च्लि इत्यस्य स्थाने सिच्, एध स आथाम् इडागमः, एध इ स आथाम् आडागमः आडजादीनाम् इत्यनेन, आ एध इ आथाम् आ एध इ स आथाम् वृद्धिः, ऐधि स आथाम् षत्वं सकारस्य षकारः, सकारस्य षकारादेशः, ऐधिष आथाम् ऐधिषाथाम् इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रे उच्यते अथ ध्वमोधस्य ढत्वं नाम बहुवचने एवं खलु। तत्र ऐधिढ्वम् इति रूपं साधनीयं। तत्र ऐधिढ्वम् इत्यत्र आहत्य षोडशरूपाणि अत्र उच्यमानानि वर्तन्ते। तेषां सिद्धिविषये कथयति व्याख्याता। अथ ध्वमोधस्य ढत्वं स्मारयति। इणः शीध्वम् इति मूले पश्यन्तु। इणः शीध्वं लुङ्लिटान् धोङ्गात्, एवं खलु। तत्र इण्णन्तात् अङ्गात् परेषां शीध्वं लुङ्लिटान् धस्य मूर्धन्यः स्यात् इति खलु अर्थः पठितः।
अतः सः अर्थः सूत्रस्य बुद्धौ स्थापनीयः। इणशीध्वमिति व्याख्याता कथयति, नाम मूले स्मारितमेव इणशीध्वं लुङ्लटान्धोङ्गात्। अग्रे रूपम् एधिढ्वम् इति, मूले एधिढ्वम् इति रूपं साधितं खलु, तर्हि कथं सिद्धिः? कथयति ध्वम् अर्थात् एध् ध्वम्, मध्यमपुरुषस्य बहुवचनविवक्षायाम् अयं प्रत्ययः इत्यर्थः। चिलि एध् चिलि ध्वम्, चिलेः सिच्, एध् स् ध्वम्, इडागमः नाम सिचः इडागमः, एध् इ स् ध्वम्, आडागमः आडजादीनाम् आ एध् इ स् ध्वम्, वृद्धिः ऐध् इ स् ध्वम्, एवं खलु। ऐधि स् ध्वम् कथयति। धिच इति सकारस्य लोपः, नाम सिचः यः सकारः वर्तते तस्य धिच इत्यनेन लोपः भवति, तर्हि ऐधि ध्वम् इति लभ्यते। कथयति इणः शीध्वम् इति धकारस्य ढत्वम्, इणः शीध्वं लुङ्लटान् ध्वङ्गात्। इणः परतः इदानीं ध्वम् अस्ति, तस्य च धकारः अपि अस्ति एव, अतः तस्य धकारस्य स्थाने मूर्धन्यत्वेन ढकारादेशः आगत्य तिष्ठति। अतः ऐधिढ्वम् इति तत्र सिद्धं भवति। सम्यक् कथयति इटः लुप्तसिज्भक्ततया, नाम इट् यः वर्तते सः लुप्तः यः सिच् तस्य अवयवः भवति, सिज्भक्ततया नाम सिज् अवयवतया, सिचः अवयवतया, सिजन्ताङ्गान्तरभूतत्वेन, एवं खलु। नाम सिजान्ताङ्गत्वं तत्र वर्तते, विकरणसहितस्य अङ्गसंज्ञा भवति इति उक्तं खलु। इडन्तस्य इण्णन्ताङ्गात्, इडन्तस्य नाम इडन्तः यावान् भागः वर्तते एधि इति, ऐधि इति कथयति इण्णन्ताङ्गत्वात्, नाम तस्य इण्णन्तत्वात् इण्णन्ताङ्गत्वं वर्तते, इण्णन्ताङ्गत्वात् इति भावः, नाम इण्णन्ताङ्गात् परतः प्रकृते ध्वमः धकारः वर्तते, तस्य च ष्टुत्वं भवत्येव, अतः ऐधिढ्वम् इति रूपं सिद्धं भवति। सम्यक्। अग्रे कथयति इड्भिन्न एवेति, मतान्तरं कथयति, मूले पश्यन्तु। इड्भिन्न एव इह इण् न इड्भिन्न एव इण् इह गृह्यते इति मते तु ऐधिध्वम्, नाम केचन तत्र इटः भिन्नः इण् एव प्रकृते विवक्षितः वर्तते। क्व इणः शीध्वं लुङ्लिटान् धोङ्गात्, इड्रूपः इण् तु न विवक्षितः वर्तते इति ये कथयन्ति तेषां मते तु अत्र ष्टुत्वं न भवति, तेषां मते तु धकारः तथैव तिष्ठति इति भावः। एवं किल। कथयति उत्तरसूत्रे विभाषेटः इत्यत्र इडग्रहणात्, इतः अग्रिमसूत्रे विभाषेटः इति सूत्रं पठ्यते, तत्र इड् ग्रहणं कृतं वर्तते इटः इत्युक्त्वा। पूर्वसूत्रे इणः शीध्वम् इत्यत्र इड्भिन्न एव इण् गृह्यते इति केचिदाहुः, नाम अत्र इड्भिन्नः एव इणः ग्रहणं भवति इति केचन जनाः आहुः, नाम कथयन्ति इति भावः। सम्यक्। कथयति तन्मते तु प्रकृते इटः परत्वात्, तेषां मते तु अत्र इटः परत्वात् धकारस्य ढत्वाभावे, नाम धकारस्य ढत्वं न भवति, यतोहि ते इणं स्वीकुर्वन्ति परन्तु इड्भिन्नम् इणं स्वीकुर्वन्ति इति भावः। कथयति धकारस्य ढत्वाभावे
ऐधिध्वम् इत्येव रूपमित्यर्थः। इदमेव रूपं भवति इति अर्थः इति कथयन्ति। एवं कथयति। इदं तु मतान्तरं भाष्यानारूढमिति सूचयितुं तु शब्दः एवं खलु मूले उक्तं खलु इड्भिन्न एव इण इह गृह्यते इति मते तु एधिध्वम्। नाम एवं रीत्या ये कथयन्ति तद् मया नाङ्गीक्रियते। कुतः? भाष्ये अयं विचारः नोक्तः वर्तते, भाष्ये अनारूढः अयं विचारः। कथयति ढधयोरिति। तथापि केषाञ्चन मतम् अस्ति, तन्मतमपि पुरस्कृत्य उक्तवान्। ते एवम् अङ्गीकुर्वन्ति इति भावः। ढधयोरिति मूले उक्तम्। ढधयोः वस्य मस्य च द्वित्वविकल्पात् षोडशरूपाणि आहत्य षोडशरूपाणि अत्र भवन्ति। कथयति भेदम् आश्रित्य। ढधयोः नाम यत्र येषां मते तु अत्र नाम मूर्धन्यादेशः भवत्येव धकारस्य, तेषां मते तु ढकारः श्रूयते। तत्र ढकारस्य येषां मते इण् नाम इड्रूपः इण् अत्र न गृह्यते, अतः प्रकृते मूर्धन्यत्वं न भवति, अतः धकारः एव श्रूयते, तेषां मते अपि। नाम ढवादीनां मते ढकारस्य, धवादीनां मते धकारस्य। अपि च किमुक्तं मूले वस्य मस्य च। एवं खलु। नाम एधिध्वम् अथवा एढिध्वम् इत्यत्र यः वकारः वर्तते, मकारः च यः वर्तते, तस्य द्वित्वविकल्पात् नाम द्वित्वस्य विकल्पः भवति। आहत्य षोडशरूपाणि अत्र भवन्ति इति भावः। सम्यक् कथयति। तत्र ढत्वा भावपक्षे धकारस्य अनचि च इति द्वित्वविकल्पात् द्विधम् एकधम् इति रूपद्वयम्। सम्यक्। नाम कथं षोडशरूपाणि भवन्ति इति परिगणनं कुर्वन्नस्ति। अस्माकं यदि अधिका स्पष्टता अपेक्षिता स्यात् तर्हि वयम् उत्तरपुस्तिकायाम् एतानि रूपाणि लेखितुं शक्नुमः। आहत्य षोडशरूपाणि लप्स्यन्ते, पश्यन्तु कथम्। अथवा बुद्धौ एव विचारणीयम् इति भावः। अस्तु, तर्हि द्वित्वविकल्पात् द्विधम् एकधम् इति रूपद्वयम्। एवं खलु। तर्हि तत्र केन अनचि च इत्यनेन, नाम धकार अचः परसेरो द्वे वा स्तः न तु अचि इति खलु उच्यते। अतः धकारस्य द्वित्वपक्षे एकं रूपं, द्वित्वा भावपक्षे एकं रूपं, रूपद्वयं लब्धं। कथयति एवं ढत्वे द्विढम् एकढं रूपद्वयम्। एवं खलु। येषां मते ढत्वं भवति नाम मूर्धन्यत्वं भवत्येव, तेषां मते ढकारद्वययुक्तम् एकं रूपं नाम द्वित्वपक्षे, तदभावपक्षे एकढकारयुक्तं रूपं। तर्हि रूपद्वयम् इतोपि जातम्। आहत्य कति रूपाणि जातानि? 4 रूपाणि जातानि। एवं खलु। अग्रे कथयति रूपचतुष्टये अपि यणोमयो द्वे वाच्ये। पूर्वं सूत्रं पठितं वर्तते खलु। क्षन्तव्यः वार्तिकं पठितं किल सन्धिप्रकरणे, तद् स्मारयति। यणोमयो द्वे वाच्ये इत्यत्र नाम इति वार्तिके मयः इति पञ्चमी, मयः इति पञ्चमीम् आश्रित्य वकारस्य द्वित्वविकल्पात् नाम मयः परस्य यणः द्वित्वं भवतु रूपचतुष्टये अपि। तर्हि तत्र नाम पञ्चमी मयः परतः यः वकारः वर्तते सः यणरूपः, सः च मयि प्रत्याहारस्थात् वर्णात् परतः वर्तते।
ध्वम् अथवा ध्वम् ढकारोऽपि मै प्रत्याहारे अन्तर्भवति, धकारोऽपि मै प्रत्याहारे अन्तर्भवति। ततः परतः विद्यमानः एषः यः वकारः, अस्य वकारस्य द्वित्वविकल्पात् कथयति एकवकाराणि द्विवकाराणि च प्रागुक्तानि चत्वारि रूपाणि भवन्ति इति। एवं खलु? एकवकारयुक्तानि रूपाणि एकत्र, द्विवकाररूपाणि युक्तानि रूपाणि एकत्र। कति जातानि? 8 जातानि किल? नाम एकवकाररूपाणि तु 4 रूपाणि आसन्नेव धकारधकारयोः विकल्पात्। तत्र वकारद्वययुक्तं रूपम् एकमेकं सर्वत्र वृद्धम्, अतः आहत्य 8 रूपाणि सम्पन्नानि, तदेव कथयति। तथा च 8 रूपाणि सम्पन्नानि, एवं खलु? अग्रे कथयति मकारस्य द्वित्वविकल्पात् एतानि 8 रूपाणि एकमकाराणि द्विमकाराणि चेति 16 रूपाणि सम्पन्नानि इत्यर्थः। मकारः अस्ति खलु अन्ते, तस्य द्वित्वविकल्पात् 8 रूपाणि यानि सन्ति तेषु सर्वत्र मकारः अस्ति एव खलु। अचः परस्य यरो द्वे वा स्तः न तु अचि, मकारः यर् प्रत्याहारे अन्तर्भवत्येव, ततः परतः अच् अपि नास्ति, अतः तस्यापि द्वित्वपक्षीयानि इतोपि 8 रूपाणि वृद्धानि अधिकानि जातानि भवन्ति, अतः 16 रूपाणि आहत्य अत्र लब्धानि भवन्ति इति भावः। एवं किल? इति कश्चन विशेषः अत्र वर्तते। परन्तु अन्येषां मते, येषां मते प्रकृते मूर्धन्यत्वं न भवति इणशीधुलुङ्टान्धोङ्कात्, तेषां मतमपि पुरस्कृत्य आहत्य 16 रूपाणि भवन्ति। अन्यथा तु ढवादिनां नाम मूर्धन्यवादिनां मते तु प्रकृते 8 एव रूपाणि स्युः। अन्ये च ये वर्तन्ते येषां मते मूर्धन्यत्वं न भवति तेषां मते अपि केवलानि 8 रूपाणि एव भवन्ति। अस्माभिः उभयोः मतं श्रूयते अथवा श्रूयमाणं वर्तते इति कृत्वा आहत्य 16 रूपाणि अत्र भवितुमर्हन्ति इत्युच्यते मतभेदेन इति भावः। सम्यक्? इति मध्यमपुरुषस्य बहुवचनस्य अपि रूपं साधितं, बहुवचने विशेषः च अत्र दृष्टः। अग्रे कथयति ऐधिषीति, मूले रूपं प्रदत्तं वर्तते ऐधिषि। कथयति लुङः इडादेशः, नाम एध् लुङ् तस्य उत्तमपुरुषस्य एकवचनविवक्षायाम् इट् इति आदेशः। एध् इट् चिलिः, एध चिलि इट् सिच्, एध स इट्, इट् अर्थात् इ इति प्रत्ययः, इट् इति प्रत्ययः। ततः कथयति इडागमः, नाम सिचः इडागमः। एध इ स इ आडागमः, आडजादीनाम् आ एध इ स इ वृद्धिः, ऐध इ स इ ऐधिसि इति जायते। षत्वमपि कर्तव्यं खलु। ऐधिषि इति रूपं सिद्धं भवति। सम्यक्? ऐधिषि। इदानीं द्विवचने बहुवचने अपि कथयति वहिमह्योस्तु चिलेः सिचि इडागमे आटि वृद्धौ ऐधिष्वहि ऐधिष्महि इति रूपे इति लुङ् प्रक्रिया। एवं खलु। वहिमहि इति भवतः उभयत्रापि चिलिप् विकरणप्रत्ययः, तस्य स्थाने सिच् इति आदेशः, सिचः इडागमः, आटि इत्यनेन आडागमः, वृद्धिः च भवति। ऐध् इ स् वहि, ऐध् इ स् महि, अस्यामवस्थायां सकारस्य षत्वम् ऐधिष्वहि ऐधिष्महि इति रूपद्वयं सिद्धं भवति इति भावः मूले अपि च यत् प्रदत्तं वर्तते इति। सम्यक्? एवञ्च लुङ्लकारः अपि अत्र सम्पन्नः भवति।
समीचीनम्। अद्यतनपाठः अत्रैव उपसंह्रियते। अग्रिमपाठे पुनः उपस्थिताः भवामः। मङ्गलं मुनि श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र भुवादिप्रकरणस्यास्य अस्माकं क्रमे 46 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।